श्रुतीनामुत्तरं भागं वेगवत्याश्च दक्षिणं कामादतिव सञ्जीयात् कश्चिदद्भुतकेसरी तपनेन्द्वग्निनयनः तापानपचिनोतु नः तापनीयरहस्यानां सारः कामासिका हरिः आकण्ठमादिपुरुषं कण्ठीरवमुपरिकुण्ठिताराधिं वेगोपकण्ठसङ्घाद्वि मुक्तवैकुण्ठबहुमतिमुपासे बन्धुमखिलस्य जन्तोर्बन्धुरपर्यङ्गबन्धरमणीयं विषमविलोचनमीडे वेगवती पुलिनकेलि नरसिंहं स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्गस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः प्रायेण प्रणिपेदुषः प्रपरुसौ योगं निजं शिक्षयन् कामानातनुतातशेषजगतां कामासिका केसरी विकस्वरनकस्वरुक्षतहिरण्यवक्षस्थली निरर्गलविनिर्गलधृतिरसिन्धुसन्ध्यायिताः अवन्तु मदनासिकामनुजपञ्चवक्त्रस्य माम् अहं प्रथमिकामितः प्रकटिता हवाबाहवः पटपटलभीषणे सरभसाट्टहासोत्पटे स्फुरत्कृतिपरिस्फुटभ्रुकुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरीं तनुजटिं भदत्तस्तना सरोजसदृशा दृशा व्यतिविजयते व्यज्यते त्वयि रक्षति रक्षकैः किमन्यैः त्वयि चारक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यं नृहरे वेगवती तटाश्रयं त्वां स्तुतः सकृतिहाष्टभिरेषबध्यैः श्रीवेङ्कटेशरतिजैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरधुरिदद्विरदेन्द्रभेदी कामासिका नरहरिर्विधनोतु कामान् इति श्रीवेदान्तदेशिककृतं ಕಾಮಾಸಿಕಾಷ್ಟಕಂ ಸಂಪೂರ್ಣಂ. ಇಂದ್ರ ಸಮಾನ ಐಶ್ವರ್ಯವನ್ನು, ಅದೃಷ್ಟವನ್ನು ಕೊಡುವ ಈ ನರಸಿಂಹ ಸ್ತೋತ್ರವನ್ನು ನೀವೊಬ್ಬರೇ ಕೇಳಿದರೆ ಸಾಕ? ನಿಮಗೆ ಗೊತ್ತಿರುವ ಎಲ್ಲರಿಗೂ ಶೇರ್ ಮಾಡಿ, ಈ ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ. ಮತ್ತೊಂದು ವಿಡಿಯೋದಲ್ಲಿ ಸಿಗೋಣ. ಜಯ ಜಯ ಶಂಕರ, ಹರ ಹರ ಶಂಕರ.